हरि ओं मित्राणि, अद्य वयं PGT पोस्ट ग्राजुएट टीचर इत्यस्य PYQ प्रीवियस् इयर् क्वश्चन् पश्यामः। प्रथमप्रश्नः किमस्ति? बाष्कलशाखा कस्य वेदस्य? बाष्कलशाखा ऋग्वेदस्य। वेदपुरुषस्य श्रोत्रं किं? वेदपुरुषस्य श्रोत्रं किं? निरुक्तं श्रोत्रम् उच्यते। रामायणस्य मुख्यं विभाजनम् उच्यते। रामायणस्य मुख्यविभाजनं काण्डं। कस्मात् वेदात् अभिनयः गृहीतः? यजुर्वेदात् अभिनयः गृहीतः। समुद्दीपितकन्दर्पा कृता गौरीप्रसादना हरलीलेव डेक्स्। एवं का कथा प्रसिद्धा? बृहत्कथा प्रसिद्धा। रघुवंशमहाकाव्ये कति सर्गाः? 49 सर्गाः रघुवंशमहाकाव्ये। कः सूर्यशतकस्य प्रणेता? मयूरः सूर्यशतकस्य प्रणेता। जयदेवस्य गीतगोविन्दे कति सर्गाः? जयदेवस्य गीतगोविन्दे 12 सर्गाः। वाजसेनयशाखायाः नामान्तरं किम्? वाजसेनयशाखायाः नामान्तरं माध्यन्दिनशाखा। वृत्रः कस्मात् अपराधात् मृतः? स्वरतः अपराधात्। कः मृतः? वृत्रः। शूर्पणखा रामं कुत्र ददर्श? शूर्पणखा रामं पञ्चवट्यां ददर्श। रूपकाणि कति विधानि? 10 रूपकाणि। कथासरित्सागरस्य रचयिता कः? सोमदेवः कथासरित्सागरस्य रचयिता। सौन्दरानन्दस्य नायिका का? सुन्दरी। हंससन्देशस्य रचयिता कः? रूपगोस्वामी हंससन्देशस्य रचयिता। मुरारिरचितं नाटकं किम्? अनर्घराघवं मुरारिरचितं नाटकं। तैत्तिरीयब्राह्मणं कस्य वेदस्य? तैत्तिरीयब्राह्मणं कृष्णयजुर्वेदस्य। वेदाङ्गज्योतिषस्य प्रणेता कः? लगधः। कः महाभारतस्य प्रणेता? द्वैपायनः व्यासः। भासस्य रामकथाश्रितं नाटकं डेक्स् प्रतिमानाटकम्। अमरशक्तिः कस्य देशस्य नरपतिः आसीत्? महिलारोप्यस्य नरपतिः आसीत्। दमयन्ती कस्य देशस्य कन्या? विदर्भस्य कन्या दमयन्ती। यक्षः केन अभिशप्तः? कुबेरेण यक्षः अभिशप्तः। चन्द्रकलानाटिका केन विरचिता? चन्द्रकलानाटिका विश्वनाथेन विरचिता। जैमिनीयशाखा कस्य वेदस्य? सामवेदस्य जैमिनीयशाखा। कल्पसूत्राणां मुख्यतः कति भेदाः? 4 भेदाः। महाभारते कस्मिन् पर्वणि भीष्मेण राजधर्मः वर्णितः? शान्तिपर्वणि। रत्नावली कीदृशं दृश्यकाव्यं? रत्नावली नाटिका। हर्षचरितं कीदृशं काव्यम्? आख्यायिका। शब्दविद्येव नो भाति राजनीतिरपस्पशा इति वाक्यं कस्मिन् काव्ये दृश्यते? शिशुपालवधे। नलचम्पूः रचयिता कः? त्रिविक्रमः नलचम्पूः रचयिता अस्ति। अद्य एतावत् प्रश्नः पुनः 32 तः नेक्स्ट् वीडियो मध्ये भविष्यति। धन्यवादः।